अत्यतिष्ठदिशाङ्गुलम् पुरुष एवेदकं सर्वं यद्भूतं यश्च भव्यम् उदामृतत्वस्य सारः यदन्नेनाद्रोहति एतावानस्य महिमा अदोऽध्यायादुश्च पुरुषः पादोऽस्येहापवात्मनः त्रिपादस्यामृतन्ते त्रिपादोद्भवतैः पादोऽस्येहापवात्मनः ततो विश्वं चक्रामदो शासनारस्यनेभे तस्माद्दलालयायत विराजोऽधि पुरुषः स्वजातो अत्यरिष्यत पत्याद्भूमे मदोपरः यत्पुरुषेण अभिषा देवा यज्ञमतन्वत वसन्तोऽस्य सीदाद्यं ग्रीष्मयुग्मशरद्दविः सप्तास्यासन् वरदयः त्रिसप्तसमितकृताः देवा यद्यज्ञं तन्वानः अभद्रं पुरुषं वसं तं यज्ञं बहिर्हि प्रोक्षन् पुरुषं जातमकृतः तेन देवा जयन्त साध्या ऋषयस्ते तस्माज्जज्ञा सर्वभूतः सभृतं वृषदाज्यं वसोगश्चागुश्चक्राभाव्यान् आरण्यार्था ग्राम्याश्च ये तस्माज्जज्ञा सर्वभूतः ऋचः सामानि जिघ्नरे चण्डागुंसि जिघ्नरे तस्मात् यजस्तस्मादजायत तस्मादस्वाजयन्त एके च भयाददः राहुल्हा जिघ्नरे तस्मात् तस्माज्जाता अजावयः यत्पुरुषं वदतुः तदिधार्यकल्पयन् मुखं किमस्य गौ बाहु राहुरूपाधमुच्येते ब्राह्मणो अस्य मुखमासीत् बाहुराजन्यकृतः ऊरोदस्य वैश्यः पद्यागं शूद्रो अजायत चन्द्रमानसो जातः चक्षो सूर्यो अजायत मुखादिन्द्रस्याग्निश्च प्राणाद्वायुर्जायत नाभ्यासेदन्तरिक्षितं शेषनद्यौ समवर्तत पत्याद्भूमे मदोपरः वेदाहमेतं वृषं हन्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृतिः भवति नान्यः पन्था विद्यते यनाय प्रजापतिश्चर्विहर्प्ये यज्ञेन यज्ञमयजन्त देवाः आर्धर्माणे प्रथमान्यासन् तेहनागं महिमानस्वजन्ते यत्र पूर्वे सात्या सन्ति देवाः अभ्यसम्भूतपृथिवीर्सात्य विश्वकर्मण समवर्तदादि तस्य त्वष्टाविरूपमेति तत्पुरुषस्य विश्वमाचारमग्रे वेदाहमेतं वृषं हन्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृतिः भवति नान्यः पन्था विद्यते यनाय प्रजापतिशरदिगर्भेऽन्तः अजायमानो बहुधा विजायते अजायमानो बहुधा विजायते तस्य धीरापर्यानन्तेऽनिम् मरीचीनामपदमिष्यन्ति वेदसः यो देवेभ्यो आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्रह्मये ऋचं ब्रह्मं जनयन्तः देवाग्रेतद प्रबन्ध यस्वैवं ब्राह्मणो विद्यात् यस्य लक्ष्मीश्च पत्नौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टं महिषाण अहं महिषाण सर्वं महिषाण ॐ दच्चम्यो रावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवे स्वस्तिरस्तनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जगातभेषजं सन्नोऽस्तु द्विपदे संचतुष्पदे ॐ शान्तिः सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनामधीतमस्तु मा विद्विषावहै ॐ शान्तिः